ವೆಲ್ಕಮ್ ಟು ಪವನ್ ಲೈಫ್ ಸ್ಟೈಲ್ ಲಾಗ್ಸ್ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಆದರದ ಸ್ವಾಗತ ಯಾರೆಲ್ಲ ನನ್ನ ವೀಡಿಯೋ ನೋಡ್ತಾ ಇದ್ದೀರಾ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ನನ್ನ ಚಾನಲ್ಗೆ ಸಪೋರ್ಟ್ ಮಾಡಿ ಇವತ್ತಿನ ದಿನ ಮಕ್ಕಳಿಗೆ ಉಪಯುಕ್ತವಾದಂತಹ ನಿತ್ಯ ಪ್ರಾರ್ಥನಾ ಶ್ಲೋಕವನ್ನು ಹೇಳ್ತಾ ಹೋಗ್ತೀನಿ ಕೊನೆ ತನಕ ನನ್ನ ವೀಡಿಯೋವನ್ನು ನೋಡಿ ನನ್ನ ಚಾನಲ್ಗೆ ಸಪೋರ್ಟ್ ಮಾಡಿ श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुसाक्षाद् गुरु महेश्वरः गुरुरेव जगत् सर्वं तस्मै श्रीगुरवे नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवास्सर्वकार्येषु सर्वदा अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्मये गणपतये नमः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं श्रीमहाविष्णवे नमः हर शम्भो शिवशंकर सर्वात्मन नमोऽस्तु ते शिवाय नमः सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते श्रीमहादेव्ये नमः अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धार्थराष्ट्रं तक्षकं कालीयं तथा एतानि नवनामानि नागानां च महात्मनां सायंकालपटे नित्यं प्रातःकाले विशेषतः तस्य विष भयं नास्ति सर्वत्र विजयी भवेत् ॐ नागाय नमः ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युनमाम्यहम् श्रीमद्योगानन्दगुरुनरसिंहाय नमः ॐ कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः श्रीकृष्णाय नमः श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनामतुल्यं रामनामवरानने श्रीरामचन्द्राय नमः ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रबद्ये ॐ अनुमते नमः ॐ सरस्वते नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा श्रीसरस्वत्ये नमः या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवै सदा पूजिता सा मां पातु सरस्वती भगवती विष्येश्च जाड्यापहा लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीम् धासी भूत समस्तविता लोकदीपुरा श्रीन्मंदकलिभव ब्रह्मेन्द्र गंगाधराक्यकुटुबिनी सरसीजा वंदे मुकुंद प्रिया महालक्ष्मी नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तेः प्रचोदयातु नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयातु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्ना रुद्रः प्रचोदया अतु दिवाकराय विद्महे प्रभाकराय धीमहि तन्नः सूर्यः प्रचोदया अतु महादेव्ये च विद्महे विष्णुपत्ने च धीमहि तन्न लक्ष्मीः प्रचोदयातु कायेन वाचा मनसेन्द्रियेर्वा बुद्धात् ಮನವಾ ಪ್ರಕೃತೆ ಸ್ವಭಾವತ್ ಕರೋಮಿ ಕಲಂಬರಸ್ವೈ ನಾರಾಯಣಾಯಿತಿ ಸಮರ್ಪೆಯ ಓಂ ಶಾಂತಿ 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 ಹರಿ ಓಂ ಈ ಒಂದು ವಿಡಿಯೋ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಇಷ್ಟ ಆಗಿದ್ದರೆ ಈ ಕೂಡಲೇ ನನ್ನ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಈ ಒಂದು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಕೊಟ್ಟು ಹೆಚ್ಚೆಚ್ಚು ಶೇರ್ ಮಾಡಿ ನನ್ನ ಚಾನಲ್ಗೆ ಸಪೋರ್ಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋ ಬರುವ ತನಕ ಧನ್ಯವಾದಗಳು